कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्री गुरुभ्यो नमः। वन्दे संस्कृतमातरं। नमः सर्वेभ्यः। सर्वे मिलित्वा पठामः। मन्दं मन्दम्। अस्तु। श्री रघुवीरगद्यम् अथवा श्री महावीर वैभवम्। जयत्याश्रितसन्त्रासध्वान्तविध्वंसनोदयः प्रभावान् सीतया देव्या परमव्योमभास्करः। जय जय महावीर महाधीर धौरेय देवासुर समर समय समुदित निखिल निर्जर निर्धारित निरवधिक माहात्म्य दशवदन दमित दैवत परिषदभ्यर्थित दाशरथि भाव दिनकर कुल कमल दिवाकर दिविशदधिपति रण सहचरण चतुर दशरथ चरमरुण विमोचन कोसल सुता कुमार भाव कंचुकित कारणाकार कौमार केलि गोपायित कौशिकाध्वर रणाध्वर धुर्य भव्य दिव्यास्त्र बृंदवंदित प्रणत जन विमत विमथन दुर्ललित दोर्ललित तनुतर विशिख विताडन विघटित विशरारु शरारु ताटका ताटकेय जड किरण शकल धर जटिल नटपति मकुट तट नटन पटु विबुध सरिदति बहुल मधुगलन ललित पद नलिन रज उपमृदित निज वृजिन जहदुपल तनु रुचिर परम मुनिवर युवति नुत कुशिक सुत कथित विदित नव विविध कथा मैथिल नगर सुलोचनालोचन चकोर चंद्र खंड परशुकोदंड प्रकांड खंडन शौंड भुजदंड। तत्र पदप्रयोगं पश्यन्तु। वृत्त्यनुप्रासः अत्र प्रसंगानुगुणं यतः अत्र शिवधनोः भञ्जनम् अतः कर्कशाक्षराणि अनुप्रासः खण्डपरशु कोदंड प्रकांड खंडन शौंड भुजदंड। न डकारयोः पुनः पुनः आवृत्तिः यतः तत्र धनुर्भङ्गः भवति एवम् अस्ति। अतः एतस्मात् चूर्णिकायाः पाठनात् पूर्वं किञ्चित् शिवधनोः कथाम् उक्त्वा अनन्तरं प्रायः अग्रे चतस्रः चूर्णिकाः मिथिलायां शिवधनुर्भङ्गः सीतारामयोः विवाहः एतेषां विषये एव अस्ति। अतः तां कथां सम्पूर्णतया उक्त्वा अनन्तरं चूर्णिकाः पाठयामि। इदानीं रामलक्ष्मणौ विश्वामित्रेण सह मिथिलां प्रविष्टवन्तौ। सर्वे जनाः तत्र सुलोचना लोचनचन्द्र चकोरचन्द्र इति उक्तं। केवलं महिलाः न सुलोचनाः न सर्वे मिथिलानगरवासिनः श्रीरामलक्ष्मणयोः दर्शनं प्राप्तुम् अत्यन्त औत्सुक्येन ते मार्गे उभयत्र स्थितवन्तः।
अनन्तरं तेषां स्वागतं करोति राजर्षि जनकः। अनन्तरं शतानन्दः, तस्य कुलपुरोहितः शतानन्दः, यथा दशरथस्य वसिष्ठः तथा जनकस्य शतानन्दः, सः गौतम अहल्ययोः पुत्रः। सर्वे राजप्रासादं गच्छन्ति, तत्र तेषां सत्कारं सर्वं भवति। अनन्तरं जनकमहाराजः तत्र शिवधनुविषये सः वदति, कथं प्राप्तं, तत्र यागं सः कुर्वन् अस्ति, तत्सर्वं सः विश्वामित्राय वदति। तत्र जनकस्य पूर्वजः देवरातः इति, सः अपि सर्वे श्रेष्ठराजानः एव सः आसीत्। सः अपि अतीव पराक्रमी आसीत्। देवाः तस्य पराक्रमेण सन्तुष्टाः। शिवधनुः, देवानां समीपे यद् धनुः आसीत्, विश्वकर्मणा धनुद्वयं निर्मितम्। एकः शिवधनुः, शिवः तत् शिवाय दत्तम्, अन्यद् वैष्णवधनुः इति विष्णवे दत्तम्। शिवः देवेभ्यः तद् दत्तवान्। देवाः देवरातस्य पराक्रमेण सन्तुष्टाः, तस्य समीपे न्यासरूपेण स्थापितवन्तः, लैक् ट्रस्ट् आर् डेपासिटेड्। तद् धनुः इदानीं जनकस्य आस्थाने अस्ति। एतन्मध्ये सीता इति पुत्री कथं प्राप्ता इत्यपि कथां वदति। भूमौ क्षेत्रे लाङ्गलकर्षणात् एता प्राप्ता। लाङ्गल इस् द प्लो। तत् सीता इति नाम सीता लाङ्गल पद्धतिः इत्येव अस्ति अमरकोशे। The name Sita itself tells it is that the mark that is done with the plow. अतः तस्य सीता इत्येव नाम। तत्र प्राप्ता सा भूमिजा, अयोनिजा एतानि नामानि। अनन्तरं जनकनन्दिनी इत्येव तस्य नाम। जनकस्य अत्यन्तप्रियपुत्री इति कारणात् सीतायाः जन्मविषये वदति जनकराजः। अनन्तरम् इदानीं सा प्राप्तवयस्का जाता। यतः सा असामान्यक्रमेण प्राप्ता, तस्याः विवाहः अपि किमपि वीर्यशुल्का इत्युक्ते सामान्यविवाहः यथा भवति तथा न करणीयः। किमपि वीर्यशुल्क, सा भूमिसुता। अतः एतद् धनुः अस्ति, यः एतस्य आरोपणं करोति तस्मै कन्या देया इति जनकः निश्चयं करोति। बहवः राजानः आगच्छन्ति, मिथिलाम् आगच्छन्ति। धनोः आरोपणं किं, तेषां किञ्चित् तस्य ग्रहणं, हस्ते ग्रहणमपि कर्तुं ते न शक्तवन्तः। जनकः निराकृतवान्, यतः तस्य मनसि यः अत्यन्त वीरः अस्ति तस्मै देया पुत्री इति आसीत्। एते राजानः ते चिन्तितवन्तः, ते बहु तेषाम् एतद् निराकरणं सोढुम् अशक्तं जातं। ते अवमानेन ते सर्वे मिलित्वा, इदानीं सर्वे पराजिताः एव, कोऽपि तत्र जयं न प्राप्तवान्। तेषामेव ते सङ्गीभूय मिथिलायाः उपरि आक्रमणं कृतवन्तः। बहु प्रजाभ्यः कष्टं दत्तवन्तः। मिथिलानगर्याः सर्वं सम्पत् सर्वं ते अपहृतवन्तः। जनकस्यापि बहु कष्टम् अभवत्। पुनः सः देवताः प्रार्थयित्वा पुनः तत्सर्वं प्राप्तवान् सः। इदानीं तस्याम् अस्मिन् घट्टे यदा विश्वामित्रः रामलक्ष्मणौ तत्र मिथिलाम् आगच्छतः, सः एतद् वदति। यदि श्रीरामः धनुषः आरोपणं तदपि वदति, देवाः गन्धर्वाः सुरासुरैः गन्धर्वैः यक्षकिन्नरैः अपि एतत् पूरयितुम् अशक्तम्।
मानुषाणां विषये किं वदामि, तथापि यदि श्रीरामः धनुषः आरोपणं करोति महान् सन्तोषः भवति इति सः जनकः तत्सर्वं वदति। जनकस्य वचनं श्रुत्वा विश्वामित्रमुनिः धनुम् आनाययितुं वदति जनकाय। धनुः कथं तस्य धनुषः सभायाम् आगमनं वाल्मीकिरामायणे भवति। 5,000 बलिष्ठसैनिकाः, सामान्याः अपि न, ते सर्वे अत्यन्त बलिष्ठाः। तादृशसैनिकाः अष्टचक्रयुत मञ्जूषायां तत्र धनुः तत्र स्थापितम् आसीत्। मञ्जूषा इत्युक्ते लैक् अ चेस्ट, a big huge box. Usually even a treasure box is called as manjusha. मञ्जूषायां धनुः स्थापितम् आसीत्। तद् धनुं बहु कष्टेन आनयन्ति, राजसभाम् आनयन्ति। जनकमहाराजः वदति कथं एतद् धनुः सुरासुरैः सर्वैः हस्ते गृह्णातुम् अथवा आरोपणं कर्तुम् अशक्तं जातम् इति वदति। तदा विश्वामित्रः वत्स राम धनुः पश्य, एतावदेव कथयति, किमपि अधिकं न वदति। वत्स राम, वत्स चैल्ड, राम धनुः पश्य, धनु तत्र अस्ति, धनुः पश्य इति वदति। यदि वयं तत्र स्मः भवामः, वयं किं कुर्मः, पश्यामः। धनुः पश्य इति उक्तवान् अस्ति, धनु पश्यामः। किन्तु रामः इङ्गितज्ञः इत्युक्ते सः विश्वामित्रस्य मनोरथम् एषः सम्यक् जानाति। विश्वामित्रस्य पूर्ववृत्तान्तं वयं ज्ञातवन्तः। सः कीदृशः ब्रह्मर्षिः, अत्यन्त श्रेष्ठमुनिः, अनन्तरम् अत्यन्त सः अतीव पराक्रमी अपि। सः धनुः पश्य इत्युक्ते रामः जानाति इदानीं किम् इति। सः पश्यति, मञ्जूषायाः समीपं गत्वा धनुः पश्यति। तद् धनुः दृष्ट्वा स्पृष्ट्वा, हस्तेन स्पृष्ट्वा तस्य आरोपणे अहं प्रयत्नं कर्तुम् इच्छामि इति वदति। तदा विश्वामित्रः, जनकः सर्वे तथा अस्तु इति ते अङ्गीकारं यच्छन्ति। सः अत्यन्त लीलया, किञ्चिदपि क्रीडा, तस्य धनुषः आरोपणं बहु कष्टकरं कार्यं न, तद् लीलया धनुः मध्ये गृहीत्वा तद् मौर्वीं, तद् धनुः एवं भवति, एवं हस्ते एवं गृह्णाति, तद् किञ्चित् तस्य मौर्वीं सः एवं गृहीत्वा तस्य इट् हेस् टु बि स्ट्रङ्ग्, तथा हस्ते एवं गृह्णाति। तदा एव मध्ये तद् धनुः महत् शब्दं कुर्वत् भग्नम् अभवत्। with a heavy sound the bow broke. तस्य शब्दः अत्यन्त महान् आसीत्, भूकम्पः इव, यथा पर्वतस्य स्फोटः भवति तथा आसीत्। तस्य शब्देन विश्वामित्रः, जनकः, रामलक्ष्मणौ एतान् विहाय अन्ये सर्वे मोहम् उपगतः। they couldn't bear that sound. केवलं विश्वामित्रः, रामलक्ष्मणौ, जनकः तत् सोढुं शक्तवन्तः। अनन्तरं कथमपि सर्वे पुनः आत्मानम् आश्वसन्तः, सर्वे अत्याश्चर्येण रामम् अपश्यन्। जनकः अत्यन्त सुप्रीतः सः। अनन्तरं मुनेः अनुमतिं प्राप्य दूतान् अयोध्यां प्रेषयति। यतः यद्यपि रामः धनुर्भङ्गं कृतवान्, सीतायाः विवाहः इदानीं यथा जनकः उक्तवान् तथा सीता रामाय देया विवाहे इति अस्ति। तथापि तस्य रामः वदति, मम पिता सूचनीयः, विवाहस्य अन्तिम निर्णयः तस्य एव इति। अतः अनन्तरं तदपि एतत् सः संस्कारवान् जनकः, अतः दूतान् अयोध्यां प्रति प्रेषयति।
सर्वे सपरिवारं दशरथः आगच्छति, मिथिलाम् आगच्छति। अनन्तरम् अत्र विवाहसिद्धताः भवन्ति। तदेव बहु श्लोकाः विवाहसिद्ध। तत् पूर्वम् उभयोः वंशयोः तत् कुलक्रमागतपरिचयम् अत्र दशरथस्य कुलस्य विषये वसिष्ठः वदति। अनन्तरं जनकस्य कुलस्य विषये शतानन्दः वदति। एवं why this is very important is in many even in Kalidasa's Indumati Swayamvara, he says kulena kantya vayasa navena gunaischa taistair vinaya pradhanaihi त्वमान् आत्मनस्तुल्यम् अमुं वृणीष्व रत्नं समागच्छतु काञ्चनेन इति वदति। तत्र यत्र विवाहः कीदृशः भवेत् चेत् अत्युत्तमः भवति इत्यपि अस्ति। उभयोः वंशयोः चरितम् उभावपि तत्र हनुमत्कृत श्री सीतारामस्तोत्रम् इति अस्ति। अत्यंत सुंदरम् अस्ति। केवलं तत्र एकवाक्यत्रयं पठामि। सः कथं वर्णयति हनुमान् यथा रामः अयोध्यापतेः पुत्रः सा जनकाधिपस्य पुत्री उभयोः किञ्चिदपि किन्तु समानता इति न उभावपि परस्पर सदृशौ इति वदति। पुंडरीक विशालाक्षं स्फुरदिन्दीवरेक्षणं। कः पुंडरीक विशालाक्षः? रामः। स्फुरदिन्दीवरेक्षणम्। इन्दीवर इत्युक्ते यत् सायंकाले चन्द्रस्य उदयेन यत् विकसितं भवति तथा तस्याः नेत्रम् एतस्य पुंडरीक नेत्रम्। कालमेघनिभं रामं कार्तस्वर समप्रभम्। कालमेघ रामस्य वर्णः किञ्चित् कृष्णवर्णः सः नीलमेघश्याम इति रामस्य विषये अपि भवति। कालमेघनिभः कालमेघः यथा इदानीं तु प्रतिदिनं वयम् अनुभवामः तादृशवर्णः रामः। कार्तस्वर समप्रभा तन्मध्ये विद्युत् सञ्चारः भवति खलु तथा सीता। अन्योन्य सदृशाकारौ त्रैलोक्य गृहदम्पती इति वर्णयति सः श्री हनुमान् तत्र। एवं परस्पर सर्वत्र यथा रामः महान् अस्ति सापि महती अस्ति। एकैक गुणे अपि तयोः सादृश्यम् अस्ति इति वर्णयति। एवम् अत्र विवाहसिद्धताः जाताः। अत्र सामान्यतया दक्षिणभारते यदा विवाहः भविष्यति तदा सीता कल्याण वैभोगम् इति गीतम् अत्यन्त सुपरिचितम्। इत्युक्ते यथा रामसीतयोः वैवाहिकजीवनं सुखमयम् आसीत् एवमेव वधूवरयोः भवतु इति आशया तद् गीतं गायन्ति। तदेव तद् पद्धति अथवा तादृश गीतगायनम् अस्ति विवाहेषु। अनन्तरं इदानीं जनकस्य हृदयशङ्का तस्य मनसि आसीत्। किं मम कोऽपि धनुरारोपणं करोति वा? मम पुत्री एषा एतस्याः का गतिः? किञ्चित् पितुः भवति सा चिन्ता तथैव एतस्यापि आसीत्। अतः धनुर्भङ्गं कृतवान्। अनन्तरं दशरथस्य आगमनेन विवाहसिद्धताः सम्पन्नाः। अनन्तरं लक्ष्मण शत्रुघ्न भरत तेषामपि विवाहः सम्पन्नः भवति। इदानीं पश्यामः। खण्डपरशु कोदण्ड प्रकाण्ड खण्डन शौण्ड भुजदण्ड। मन्दं मन्दं वदामि। ये इच्छन्ति लेखितुं शक्नुवन्ति अथवा शृण्वन्तु। अहं द्विवारं वदामि। श्रवणेन एव महान् लाभः अस्ति। यदि आवश्यकं तदा लिखन्तु। खण्डपरशुः इत्युक्ते शिवः। शिवस्य 48 नामानि सन्ति अमरकोशे। तदेव कवेः चातुर्यम् अथवा औचित्यं कथं सः पदानां प्रयोगं करोति इति एतेन ज्ञायते। बहु नामानि सन्ति। शिवः इत्यस्ति,
शिवः इत्युक्ते मङ्गलकरः इति अस्ति, किन्तु अत्र खण्डपरशुः इति प्रयोगः शिवस्य। अत्र कथा द्वयम् अस्ति। परशुः कस्यापि खण्डितः, कस्यापि गर्वितस्य परशुः that was cut by शिवा, खण्डितः इति, अतः तस्य खण्डपरशु इति नाम विशेषणम्। अनन्तरं परशु इति एकः राक्षसः आसीत्, तस्य संहारं कृतवान् शिवः इत्यपि खण्डपरशुः इति नाम अस्ति। अस्तु, खण्डपरशु, खण्डपरशोः इति यदि अत्र समासं कुर्मः, खण्डपरशोः अथवा अत्र गिरीशस्य अथवा शिवस्य कोदण्डप्रकाण्ड, कोदण्ड इत्युक्ते धनुः, अनन्तरकाले कोदण्ड इत्युक्ते रामस्य धनुषः नाम अभवत्, किन्तु कोदण्ड इति पदस्य अर्थः धनुः इत्येव। कोदण्डप्रकाण्ड, प्रकाण्ड इत्युक्ते श्रेष्ठ, अत्रापि बहु पदानि सन्ति श्रेष्ठ इति पदस्य अमरकोशे। यदि भवन्तः इच्छन्ति किञ्चित् एतद् कर्तुं शक्नुवन्ति भवन्तः प्रकाण्ड इति पदस्य अन्य अन्य समानार्थकपदानि। कोदण्ड इत्युक्ते धनुः, प्रकाण्ड इत्युक्ते श्रेष्ठः इत्युक्ते अस्य खण्डपरशु कोदण्डप्रकाण्ड इत्यस्य अर्थः श्रेष्ठ शिवधनोः, धनुषः। खण्डपरशोः गिरीशस्य कोदण्डप्रकाण्डं धनुश्रेष्ठम् अथवा धनुश्रेष्ठस्य खण्डन, खण्डने अथवा भञ्जने, शौण्डः समर्थः, भुजदण्डः, भुजदण्ड इत्युक्ते भुजबलवान्, यः शिवधनुर्भञ्जने अत्यन्त समर्थ भुजबलवान्। हे राम जय जय। पुनरेकवारं वदामि, भवन्तः एवं कर्तुम् अर्हन्ति, एकैकपदस्य केवलम् अर्थं लिखन्तु, अनन्तरं भवन्तः एव तन्मध्ये खण्डपरशोः, षष्ठीविभक्तिः अस्ति, शिवस्य अथवा ईश्वरस्य, कोदण्ड धनु, किं तत्र का विभक्तिः भवति, पुनः धनुषः, धनुः, धनु प्रकाण्ड श्रेष्ठस्य, श्रेष्ठधनुषः, खण्डन भञ्जने, खण्डने भञ्जने, शौण्ड इत्युक्ते अत्यन्त समर्थ, अत्यंत शक्तियुत, भुजदण्ड भुजबलवान्। Victory to you, O Lord Rama, who broke the bow of Lord Shiva with his strong arms. भुजदण्ड इत्युक्ते तस्य भुजबलस्य विषये अत्र स्तुतिः। अग्रे गच्छामः। इदानीं मध्ये किञ्चित् तदेव एकत्र तस्य बहु भीकर कथं धनुर्भङ्गं कृतवान् इति, अनन्तरं तथा अस्ति किन्तु तस्य नेत्रे क्रोधः अस्ति वा नास्ति, तद् अत्र पुनः तस्य नेत्रयोः सौन्दर्यवर्णनं। चण्डकर किरण मण्डल बोधित पुण्डरीक वनरुचि लुण्टाक लोचन। चण्डकर किरण मण्डल बोधित पुण्डरीक वनरुचि, पुण्डरीक वनरुचि एकपदं कर्तुं शक्यते पठनसमये, पुण्डरीक वनरुचि लुण्टाक लोचन। चण्डकर किरण, संस्कृतसाहित्ये, केवलं संस्कृतसाहित्ये इति न, भारतीयसाहित्ये एव कमलपुष्पस्य अत्यन्तं महत्त्वम् अस्ति। कमलपुष्पस्य विषये बहु वैज्ञानिकाः अपि तस्य विषये बहु वदन्ति। किमर्थं कमलपुष्पस्य तादृशं महत्त्वम् इत्युक्ते, पङ्कज, पङ्के रोहति। पङ्क इत्युक्ते किं, स्लश्, केसरु अथवा मलिन, तद् किं भवति, तत्र मालिन्यं भवति, तन्मध्ये कमलपुष्पं रोहति। एकं तु यद्यपि अस्मान् परितः विद्यमानः प्रदेशः कलुषितः अस्ति,
तन्मध्येपि निर्दोषः भवितुं शक्यते, किमपि वस्तु इति द्योतयितुं प्रायः तथा अस्ति, अथवा सः दोषः किञ्चिदपि तस्य लेपः अपि न भवति। कमलपुष्पं कियत् सुन्दरं भवति, कमलपत्रमिव तथैव, पद्मपत्रमिवाम्भसा इति गीताचार्यः वदति। अस्माभिः कथं वर्तितव्यं, कथं भवितव्यम् इति, यथा पद्मपत्रे जलबिन्दुः भवति, तद् कथं भवति, पद्मपत्रस्यापि वैशिष्ट्यमस्ति। यद्यपि जले निमग्नः भवति, तस्य आर्द्रता न भवति, तथा यथा अन्य पत्राणां पर्णानां विषये भवति तथा। जलबिन्दुः यदा पत्रस्योपरि पतति, एवं कुर्मः चेत् तद् मुक्ता, तत् सत्सङ्गस्य विषयेपि मुक्ताकारतया तदेव नलिनीपत्रस्थितं राजते इति वदति। मध्यमानां सङ्गेन मनुष्यस्य कथं सम्माननं किञ्चित् वर्धते। पूर्वं कथं भवति, सन्तप्तायसि संस्थितस्य पयसो नामापि न श्रूयते। यदा अयसः, अयः इस् अयन्, हाट् अयन्, यदा जलबिन्दुः पतति तत्र जलम् आसीद्वा न वा इत्यपि न ज्ञायते। मुक्ताकारतया तदेव नलिनीपत्रस्थितं राजते। तत् किञ्चित् तस्य स्थितिः इतोपि किञ्चित् उत्तमतरं भवति। मुक्ताकारते, डजन्ट् बिकम् अ पर्ल् बट् लुक्स् लैक् अ पर्ल्। स्वात्यां सागर शुक्ति संपुटगतं तज्जायते मौक्तिकं, प्रायेणाधम मध्यमोत्तम गुणाः संसर्गतो जायते इति। तत्रापि like the true, just like a true pearl, when we are in good company we will attain that status, तथा सुभाषितम् अस्ति। अस्तु, अत्र केवलं प्रसङ्गवशात् उक्तवती। पद्मपत्रस्य विषये उक्तवती, पद्मस्यापि तथैव। अनन्तरं कमलं कदा विकसति? They say the lotus needs at least 5 hours of direct sunlight. अतः अनन्तरम् एतादृश सर्वदा मेघाच्छन्नः आकाशः यदा भवति तदा कमलस्य बहु दुःखं भवति, बहु म्लानवदनं भवति कमलं। किन्तु यदा तीक्ष्णकिरणाः, सूर्यस्य तीक्ष्णकिरणाः भवन्ति तदा अत्यन्तसुन्दरं तत् कमलं विकसति। अतः चण्डकरकिरण, तत्र कवीनां प्रयोगे अपि केवलं विकसितकमलम् इति न, चण्डकरकिरणमण्डल। चण्डकरः इत्युक्ते तीक्ष्ण, चण्ड इत्युक्ते क्रूरः अथवा तीक्ष्णः इति अर्थः। चण्डकरकिरण, किरणाः मरीचयः, अंशवः। किरण इति पदमेव सुलभम् अस्ति। चण्डकरकिरण इत्युक्ते अत्यन्त तीक्ष्णकरकिरणैः, किरणमण्डलेन। सूर्यमण्डलं यदा किञ्चित् उपरि आगच्छति, सूर्यः यदा उदेति तदा तस्य किरणानि मृदूनि न भवन्ति, किञ्चित् तीक्ष्णाः। यथा उपरि आगच्छति तस्य किरणाः तीक्ष्णाः भवन्ति। तादृश तीक्ष्णकिरणेन, किरणमण्डल इत्युक्ते द हालो अराउण्ड् द सन्। चण्डाः क्रूराः, किरणाः अंशवः अथवा मरीचयः अथवा उष्णरश्मयः इति वक्तुं शक्यते। तस्य मण्डलेन, तस्य बिम्बेन, सूर्यबिम्बेन, तादृश तीक्ष्णकिरण, सूर्यस्य तीक्ष्णकिरणेन बोधित, बोधित इत्युक्ते विकसित। बोधनम् इत्युक्ते अस्माकमपि बोधः, बोधना, बोधनम् इति भवति, ज्ञानबोधनम् इति। बोधनम् इत्युक्ते किं? यद् लैक् किण्ड्लिङ्ग्, किण्डल् दट् whatever that hidden knowledge is there. So both, even to get up it is bodhanam. Ataha bodhita ityukte vikasita.
पुण्डरीक अत्र केवलम् एक कमलं न पुण्डरीक वनरुचि पुण्डरीक इत्युक्ते कमलस्य नाम पुण्डरीक पुण्डरीकाणां तत्र पद्मानां वन इत्युक्ते समूहः पुण्डरीक समूह कमलसमूहः समूहस्य रुचिः इत्युक्ते दीप्तिः कान्तिः कान्तेः षष्ठी तत्रापि लुण्टाकलोचना लुण्टाकः इत्युक्ते कः तस्करः चौरः दस्युः न भवति दस्युः सामान्य इस् ए डकैट आर् ए वे लेयर् लुण्टाकः इत्युक्ते तस्करः राबर् लुण्टाकलोचना इदानीं पश्यामः किम् इति रामस्य नयनसौन्दर्यवर्णनं तत् कथम् अस्ति कमलम् अस्ति कमलं कीदृशं कमलम् अत्यन्त सुन्दर विकसितं कमलं कथं विकसितं सूर्यस्य तीक्ष्णकिरणेन विकसित कमलं तादृश कमलानां समूहः वन इत्युक्ते बहवः सन्ति इदानीं किञ्चित् कल्पनां कुर्वन्तु एकत्र बहु सुन्दर कमलानि सन्ति ते सर्वे अत्यन्त सुन्दर विकसितानि सन्ति तस्य सौन्दर्यं यदस्ति तत्सर्वं रामस्य नेत्रद्वन्द्वं तत् सौन्दर्यम् अपहरति तादृश सौन्दर्यम् अस्ति रामस्य नयनयोः लुण्टाकलोचना victory to you O Lord Rama who is the proud possessor of an eye charm that stole the beauty of a lotus forest एतत् बहु सामान्य अनुवादः अस्ति तदेव अन्यस्यां भाषायां तस्य तादृश अत्यन्त सत्वयुतं न भवति केवलं यद् आवश्यकं तद् अत्र अस्ति तावदेव किन्तु यद् वयं मूल संस्कृतेन एव यदा एतस्य आस्वादनं क्रियते तत् महान् तदेव अत्यन्त सूक्तं भवति इति अहं मन्ये अतः प्रभाकरेण विकसितस्य प्रभाकरस्य तीक्ष्णकिरणैः विकसितस्य कमलसमूहस्य सौन्दर्यापहारक नयनवान् हे राम जय जय प्रथम चूर्णिकायाम् अद्यतन शिवधनुर्भङ्गस्य केवलम् एवं लिखन्तु तस्याः चूर्णिकायाः पार्श्वे जस्ट वन लाइन शिवधनुर्भङ्गः यत्र रामस्य लोचन सौन्दर्य वर्णनम् एतदेव पर्याप्तं यदा एवं लिखन्ति अनन्तरम् एकैकपदं भवन्तः पुनः स्मृतिः किं तद् स्मृत्वा किं चण्डकर इत्युक्ते किं किरण मण्डल बोधित एकैकस्य पदस्य that will be a revision as well as that will enhance your knowledge also बहुपदानां प्रयोगः कृतः अद्य एतेषां पुनः पुनः समानार्थकपदानां परिचयः अपि प्राप्तः अन्यद् आवश्यकं चेत् अमरकोशं द्रष्टुम् अर्हन्ति भवन्तः अतः केवलं चूर्णिकायाः पठनं कण्ठपाठकरणं न भाषाभ्यासः अपि करणीयः अनन्तरं कवेः प्रतिभायाः परिचयः कस्मिन् प्रसङ्गे कीदृशपदानाम् उपयोगः भवति कदाचित् ललितानि पदानि भवन्ति कदाचित् अत्र कर्कशव्यञ्जनानि इत्युक्ते श्रोतुं किञ्चित् खण्ड परशु कोदण्ड प्रकाण्ड खण्डन शौण्ड भुजदण्ड बहु तत्र तादृश माधुर्यं नास्ति यतः तत्र शिवधनुः तादृश शब्दं शिवधनुषा उत्पादितम् अतः अत्रापि श्रोतुं किञ्चित् वा तस्य अनुभवः भवतु इति धिया प्रायः देशिकैः एतादृश पदप्रयोगः कृतः द्वितीयं चण्डकर किरण मण्डल बोधित
पुण्डरीकवनरुचि लुण्टाकलोचना। पठनसमये एवं कर्तुं शक्यते। चण्डकरकिरणमण्डलबोधित तत् एक श्वासे पठन्तु. No, let there be no pause there because सूर्यकिरणमण्डलेन विकसितस्य इति अर्थं ददाति. अतः चण्डकरकिरणमण्डलबोधित किं बोधितं किं बोधितस्य पुण्डरीकवनरुचि. तत् पुनः एकपदं. यद्यपि अत्र पृथक् पृथक् अस्ति, इदानीं यदा भवन्तः अर्थं जानन्ति, you can do like this. पुण्डरीकवनरुचि. पुण्डरीक is kamala, vana is samuha, lot of or full pond, a pond full of lotus flowers. Pundarika vana ruchi is the beauty, kanti, deepti, tatha. Pundarika vana ruchi. Luntaka. Luntaka is a thief or a robber. Rama's eyes are so beautiful that it will take away the beauty of all those freshly blossomed lotuses, a full forest of lotus. Tatha tasya netra nayana saundaryam asti iti atra. Rajivaksha, Rajiva Lochana, Neeraja Lochana, Bahu गीतेषु तदस्ति. रामस्य नेत्रसौन्दर्यस्य वर्णनम् अस्ति. अस्तु, तद् यदा प्रसङ्गानुगुणं वदामि, यदा आगच्छति. अत्र अन्यदेकम् अस्ति कमलस्य विषये. केवलम् एवमेव. A lotus is symbolic of revival because every night it withers and miraculously reblooms in the morning. A lotus seed can withstand thousands of years without water, able to and the seeds are able to germinate over 2 centuries later. That is the speciality of this lotus. And without bothering about the surrounding, it performs its job, that is blossoming. The external factors do not affect its blooming. That is one biggest, because of that it is symbolic of that. Lotus is always a symbol of beauty, prosperity and fertility also. Asmakam Puraneshu tu Padmasana, Brahma Padmasana, Saraswatyaha, Lakshmyaha Haste Kamalam Asti. Kamalam vina asmakam Rashtra Pushpamapi Kamalam eva. Kamala Sati Mukha Kamala Padaravindena Kararavindena Padaravindam Mukharavinde Viniveshayantam Vatasya Patrasya Puteshayanam Balam Mukundam Manasasmaram. Bahushu Shlokeshu Aravinda, Kamala, Rajiva, etadrisha namani vina tasya varnanameva na bhavati. Tatha asti. Prayaha atra samshayaha nasti iti manye. Agrima etat pashyamaha. Mochita janaka hridaya shankatanka. Idanim katham janimaha. Ataha atra kleshaha nasti eva. Dhanushah bhanjanena janakasya shanka atanka yat sarvam asi tat sarvam idanim apagatam. Mochita janaka hridaya shankatanka. Mochita ityukte mukta. Mukta ityapi bhavati athava मुक्तः निराकृतः इति न मुक्तः इत्येव उचितं भवति. मोचित मुक्तः जनकहृदय जनकराजस्य हृदयस्य
अथवा जनकमहाराजस्य हृदय इत्युक्ते तस्य अन्तःकरणे, तस्य मनसि अन्तः शङ्कातङ्क, शङ्का अनन्तरम् आतङ्कः। शङ्का किमर्थं? धनुरत्नस्य आरोपणं भवति वा न वा इति शङ्का। अनन्तरं पुत्री एवमेव अविवाहिता एव भवति वा इति आतङ्कः। मोचित जनक हृदय शङ्कातङ्क। अत्र रामस्य सम्बोधनम्, ओ राम, victory to you, O Lord Rama, who freed the heart of Janaka from doubt and fear. To you, Jaya Jaya. तादृशः त्वं जय जय इति। अहं पुनः पुनः वदामि, अत्र प्रत्येकं रामस्य सम्बोधनम्, अतः शङ्कातङ्कः रामः, that's an adjective. मोचित जनक हृदय शङ्कातङ्कः श्रीरामः, तादृशः तस्य सम्बुद्धिः, सम्बोधनं, हे राम, यः ईदृशः अस्ति, त्वं जय जय। जनकराजस्य मनःशङ्कां भीतिं च परिहृतवान्। मोचित इत्युक्ते परिहृत इति भवति। मुक्त, परिहृत, निराकृत, तत्सर्वं डिपेण्डिङ्ग् आन् द काण्टेक्स्ट्, भिन्न भिन्न। He was freed of, he was relieved of that feeling, fear as well as doubt whether anybody will string the bow or not. Mochita janaka hridaya shankatanka Rama jaya jaya iti. Etat agrimam परिहृत निखिल नरपति वर्ण जनक दुहितृ कुजतट विहरण समुचित करतला। प्रायः सम्पूर्ण गद्ये 94 चूर्णिकाः सन्ति। तत्र केवलं चूर्णिकाद्वयं सीता विषये तस्याः प्रीतिं वर्णयतः। अत्र एकम् अस्ति, पुनः अयोध्याकाण्डे, अयोध्याकाण्डे एव सत्यं, तत्र अस्ति। अत्र तस्य भुजबलस्य विषये उक्तं, दुर्ललित दोर्ललिता इति सर्वम् उक्तं। प्रधानतया रामः वीरः, रामस्य वीर्यमेव अस्मिन् गद्ये वर्णितम्। अतः अत्र सीतापहरणं नास्ति, तादृश प्रसङ्गाः अत्र न वर्णिताः। यतः तत्र रामस्य वीर्यगुणस्य प्रशंसा कुत्र भवति, अतः तद् नास्ति, तत्तु अकार्यं रावणेन कृतम्। अनन्तरं रामः किं कृतवान् इत्येव अस्माकं लक्ष्यं खलु, अतः तदपि नास्ति। अस्यां चूर्णिकायां रामः यद्यपि दुर्ललित दोर्ललिता, राक्षसानां संहारे तस्य अत्यंत सुंदर बाहु अपि कथम अतीव उग्रौ आस्ताम् इति वर्णितम्। तौ एव बाहु इदानीं पाणिग्रहण, सीतारामयोः विवाहः जातः। सः एव अत्यंत प्रीत्या जनकसुतया सीतया सह पतिः भूत्वा अत्यंत प्रीत्या सह व्यवहरति इति वक्तुम् एषा चूर्णिका अस्ति। परिहृत निखिल नरपति वर्ण जनक दुहितृ कुजतट विहरण समुचित करतला। परिहृत, परिहृत इत्युक्ते निराकृत इति, तस्य दट् रिजेक्शन आर् तदेव अत्र अस्ति वा, किमपि लिखितवती, रिजेक्टेड इति अस्ति। परिहृत निखिल नरपति वर्ण, बहवः राजानः आगताः, ते सीतां वरयितुं बहु इष्टवन्तः। अनन्तरं जनकं पृष्टवन्तः अपि, किं कुर्मः चेत् भवान् पुत्रीं ददाति इति। ते अत्यन्त जिज्ञासवः, ते ज्ञातुम् इच्छन्ति स्म। अनन्तरं जनकः वदति वीर्यशुल्कः देयः इति। वीर्यशुल्कः कः देयः इति पृच्छन्ति। अनन्तरं धनुः दर्शयति, एवमेव। अनन्तरं सर्वे निराकृताः सीतया न, जनकेन। परिहृत निखिल नरपति वर्ण, परिहृत इत्युक्ते
तस्य प्रत्याख्यातम् इत्यपि अस्ति पदं निराकृत इति वदामः। निराकृतं निखिल नरपति समस्त राजश्रेष्ठानां नरपति सामान्य राजानः न। वाल्मीकि रामायणे यथा वयं रामायण सीरियल पश्यामः तत्र सर्वे सभायाम् आगच्छन्ति, एकैकः आगच्छति धनुरारोपणे प्रयत्नं करोति, अनन्तरम् एवं सः पराजितः अवमानितः भवति, स्वस्थानं गच्छति, तथा किमपि नास्ति एव। किन्तु तदपि कवेः कल्पना, तत्र बाधा मूलकथायाः बाधा किमपि नास्ति। यतः पूर्वं यत् प्रवृत्तं यद् जनकेन विश्वामित्र रामलक्ष्मण सकाशे यदुक्तं तद् काल्पनिकरूपेण एवं प्रायः एवमेव कृतं स्यात् तैः इति तस्य वर्णनम्। अतः परिहृत निखिल नरपति वर्ण, परिहृत इत्युक्ते निराकृत, निखिल नरपति समस्त राजश्रेष्ठानाम्। अत्र यदि विभक्तिम् इच्छन्ति परिहृतं निखिल नरपतीनां वर्णं, वर्ण इत्युक्ते प्रार्थना, वर्णं प्रार्थनां जनक, वर्ण जनक, जनकेन एव एतत् सर्वं निराकृतं। तादृशजनकस्य दुहिता, दुहिता इत्युक्ते पुत्री, कुजतटविहरण तस्याः वक्षस्थले क्रीडितुं यथा योग्यं, समुचित करतला सुयोग्यं करतला हस्तौ यस्य सः। अत्र सम्पूर्णतया तस्य विवाहः, तदनन्तरं तत्पश्चात् रामसीतयोः परस्पर प्रीति व्यवहारः वर्णितः अस्यां चूर्णिकायां। या पितुः आदेशेन समस्त राजश्रेष्ठान् निराकृतवती, सा स्वयं न। अत्र पुनः जनकदुहितृ, जनकस्य आदेशेन, जनकः एव स्वयं करोति, एतस्याः प्रवेशः एव न भवति। येन जनकेन बहवः श्रेष्ठराजानः अशक्ततया, तेषाम् अशक्ततया ये निराकृताः, तादृश जनकसुतायाः पाणिग्रहणेन तया सह विहारं कर्तुं योग्यवान् राम जय जय। तथा कुर्वन्ति चेत् तत्र अर्थः सम्यक् भवति। समस्त राजश्रेष्ठानां प्रार्थना यया तिरस्कृता तस्याः सीतायाः हृदयं जितवान्, हे राम जय जय। Victory to you, O Lord Rama, who alone could win Sita's heart. यतः निखिल नरपतीनां वर्णं परिहृतं एतया, who had rejected the offers of many great kings. जय जय। अस्तु, अत्र स्थगयामः। प्रश्नाः सन्ति वा पश्यामि। सीता इति पदस्य अर्थः the flow when as we are flowing, we do not flow, but as somebody is flowing, that mark that it makes in the field, that is called Sita. Sita Langala Paddhatihi ityeva asti. Langala Paddhatihi ityukte, as the flow moves, it makes a mark, that is called as Sita. अनन्तरं इंगितम् इत्युक्ते किम् इत्युक्ते, इंगितपदस्य अर्थः, उदाहरणं ददामि। गृहे किं भवति, वयं किमपि पुत्रं वा पुत्रीम् आह्वयामः, किमपि अर्धमेव वदामः, पूर्णं
तस्मिन् प्रसङ्गे भवान् अथवा भवती पाकशालायाम् अस्ति इति चिन्तयतु, अथवा हस्ते वार्तापत्रिका अस्ति इति चिन्तयन्तु। पुत्रम् आह्वयति, मम एतद् आनयतु इति केवलं सर्वनाम्ना निर्देशं करोति। एतद् आनयतु, यु ब्रिङ्ग् मी दिस् इति वदति। तदा सः पुत्रः चतुरः अस्ति चेत् सः जानाति, ओ उपनेत्रम् इच्छति पिता इति। सः गत्वा आनयति। केवलम् अत्र एवं पश्यति चेदेव ज्ञानं भवति, ओ किमपि अन्विषन् अस्ति उपनेत्रस्य, अतः आनयामि इति। अथवा पाकशालायाम् अपि तथैव इङ्गितज्ञ केवलं किमपि न वक्तव्यं, दर्शनेन एव यज्ञायते तद् इङ्गितज्ञः इति। सीता माता अपि सा तत्र आसीद् वा न वा न उक्तं। तत्र शिवधनुर्भङ्गसमये तत्सर्वम् अहम् उक्तवती। सा तत्र अस्माकं कल्पनायां यदस्ति, सा सीता हस्ते वरमालां गृहीत्वा तिष्ठति। अनन्तरं यदा रामः धनुर्भङ्गं करोति, झटिति सा आगत्य वरमालां रामाय समर्पयति इति। तथा किमपि नास्ति एव। केवलं वाल्मीकिरामायणे तथा स्वयंवर चित्रणम् एव नास्ति। जनकः केवलं यद्यत् प्रवृत्तं, कथं बहवः श्रेष्ठराजानः आगताः, बहु वीराधिवीराः अत्यन्तपराक्रमिणः आगताः, तैः अपि तत् सर्वं कथं धनुषः किञ्चित् मञ्जूषायाः उपरि तद् हस्ते ग्रहीतुम् अपि कथम् अशक्तं, पुनः आरोपणे किं, फस्ट् they could not lift that bow itself, and what to talk about stringing that bow. So that didn't happen. That is the story what Valmiki says. And just based, and Vishwamitra and Rama Lakshmana are also very curious to see that bow. So Vishwamitra yada Janakarajam adishati dhanuho sabham anayayetu iti, tada I told 500 or 5,000 soldiers, they bring the bow that is kept on a huge box which has 8 very huge wheels. On that bow has been kept, that is brought to the sabha. So Sita is not seen to be in the picture. Astu punaha asyaha churnikayaha artham vadami. Parihrita nikhila narapati varana janaka duhitra kuchatata viharana samuchita karatala. अत्र प्रधानतया एकैकपदस्य जनकदुहितृ कुचतट विहरण तत्रैव अर्थस्य प्रायः सौन्दर्यं पूर्णतया दातुं न शक्यते। अत्र तात्पर्येण किम् अस्ति इत्युक्ते, जनकेन सर्वेषां समस्त राजश्रेष्ठानां समस्त राजश्रेष्ठाः निराकृताः। निराकरणार्थं कारणं किम् आसीत्? ते धनुरारोपणे असमर्थाः। अतः महाराजः अत्यन्त दुःखितः, अत्यन्त निराशापीडितः अपि। तादृशस्य जनकस्य दुहितृ शब्दः दुहिता, तनया, आत्मजा, पुत्री इति जनकदुहितृ। कुचतट इत्युक्ते तस्याः वक्षस्थले। इदानीं यः श्रीरामः पूर्वं ताटकावधं कृतवान्, अनन्तरं पुनः बहु राक्षसान्, सुबाहु, मारीच, सुबाहोः वधं कृतवान्, मारीचस्य बहु दूरं क्षिप्तवान्, सुबाहोः वधं कृतवान्, राक्षसानां विध्वंसने एव एतावत् पर्यन्तं तस्य हस्तौ केवलं अत्यन्त शिक्षणकार्ये एव निरतौ। तस्य भुजौ अथवा हस्तौ, तादृशहस्तौ इदानीं सीता अत्यन्त कोमला राजकुमारी सा।
तया सह विहरणे तयाः सह यदा व्यवहारं करोति इदानीम् एवं करोति यत्किमपि करोति सः पतिः तथा तादृश कठोरौ बाहु अपि इदानीं सीतायाः विवाहानन्तरं समुचितकरतल विहरण समुचितकरतल इत्युक्ते इदानीं दुष्ट शिक्षण शिष्ट रक्षण इति वदामः नरसिंहस्य नरसिंहावतारविषये अपि भवति यथा नरसिंहः आविर्भावः भवति स्तम्भेन सः आगच्छति तस्य कर्णस्य वर्णनमपि भवति तत्र कामासिकाष्टकम् इति वेदान्तदेशिकानाम् एव अस्ति सटापटल भीषणे सरभसाट्टहासोद्भटे स्फुरत्कृति परिस्फुटत् भ्रुकुटिकेऽपि वक्त्रे कृते कृपा कपटकेसरिन् दनुजडिम्ब दत्तस्तना सरोज सदृशादृश व्यतिभिषज्यते वेच्यते इति आचार्याः तत्र वदन्ति तत्र नरसिंहावतारस्य उद्देशः कः हिरण्यकशिपोः वधान प्रह्लादः यदुक्तवान् सर्वत्र अस्ति नारायणः सर्वत्र अस्ति इति यद् उक्तवान् तत् भक्तवचनं सत्यापयितुं सः आगतवान् अनन्तरं एषः दुष्टः हिरण्यकशिपुः तस्य वधं कृत्वा तस्य नेत्रे अग्निम् उत्पादयतः तथा अस्ति किन्तु ते एव नेत्रे सरोज सदृशा प्रह्लादस्य ईक्षणे तादृश क्रौर्यम् अस्ति वा नेत्रे न तद् अत्यन्त यथा कमलनेत्रः अस्ति भगवान् तत् अत्यन्त प्रीत्या भक्तं पश्यति एवमेव तस्य करतल इत्युक्ते तस्य हस्तौ कथम् आस्ताम् इति यथा राक्षसध्वंसे अत्यन्त कठिनौ क्रूरौ आस्तां तावेव जनकनन्दिन्या सीतया सह व्यवहारे अत्यन्त मृदु अत्यन्त कोमलौ आस्ताम् इति उक्तमस्ति अस्तु प्रायः अत्र स्पष्टता अस्ति इति मन्ये अस्तु ऐक्यमन्त्रेण समापयामः यतः अत्र स्थगयामि यतः अग्रिमचूर्णिकाद्वयमपि परशुरामस्य गर्वभङ्गस्य अतः तद् परश्वः कुर्मः तथा परश्वः बालकाण्डस्य समाप्तिः भवति एतेन कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः धन्यवादाः परश्वः पुनर्मिलामः।